ॐ श्रीकृष्णाय परब्रह्मणे नमः अत श्रीमन्नारायणीयं चतुर्विंशं दशकं प्रह्लादचरितवर्णनं हिरण्याक्षे पोत्रिप्रवरवपुषा देवभवता हते शोकक्रोध ग्लपितधृतिः एतस्य सहजः हिरण्यप्रारम्भकशिपु अमरारातिसदसि प्रतिज्ञा मातेने तव किल वधार्थं मधुरिपो विधातारं घोरं स खलु नचिरतः पुरः कुर्वन् सुरनरमृगाद्यै अनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन् इन्द्रादहरथ दिवं त्वामगणयन् निहन्तुं त्वाम् भूयस्तव पदम् अवाप्तस्य चरिपोः बहिर्दृष्टे अन्तर्ददित हृदये सूक्ष्मवपुषा नदन् तत्राप्य किल भुवनान्ते च मृगयन् बियायातं मत्वा सकलुजितकाशीनिववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेः अधिगतभवद्भक्तिमहिमा सवैजात्या दैत्यः शिशुरपि समेत्य त्वैरतिं गतस्त्वद्भक्तानां वरदपरमोदाहरणताम् सुरारीणां हास्यं तव चरणदास्यं निजसुते सदृष्ट्वा दुष्टात्मा गुरुभिः अशिशिक्षिरममुं गुरुप्रोक्तं च असौ इदमिदम् अभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमिति परिपृष्टे ततनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येति अभिविदन् वदोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनवशन गराहारविदुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नै विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्च सान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वम् परममपि विज्ञानमशिषत् पिता शृण्वन् बाल प्रकरमखिलं त्वत्स्तुतिपरं वृषान्दप्राहैनम् कुलहतककस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति अरे क्वासौ क्वासौ सकलजगदात्मा हरिति प्रबिन्ते स्म स्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् माम् अत श्रीमन्नारायणीये चतुर्विंशं दशकं समाप्तं श्रीहरये नमः रमा रमणगोविन्द गोविन्द श्रीकृष्णार्पणमस्तु